मध्याह्नम्। कुशलम्। अस्तु। मम नाम गोपालः। मम नाम गोपालः। अहम् शिक्षकः। अहम् शिक्षकः। भवान् कः? अहम् छात्रः। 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 हाँ। अहम् छात्रः। शोभनम्। अहम् शिक्षकः। भवान् कः? अहम् छात्रः। उत्तमम्। अहम् शिक्षकः। अरुणा, भवान् कः? छात्रः। अहम् छात्रः। अहम् शिक्षकः। ओह, शोभनम्। अहम् शिक्षकः। भवान् कः? छात्रः। हा, संपूर्णं वाक्यम्। अहम् छात्रः। अहम् छात्रः। उत्तमम्। अहम् शिक्षकः। भवती का? अहम् छात्राय। छात्रा। छात्रा। हा, अहम् छात्रा। अहम् छात्रा। अहम् शिक्षकः। भवती का? अहम् छात्रा। निकिता, भवती का? अहम् छात्रा। अहम् छात्रा। उत्तमम्। कोमल, भवती का? अहम् छात्रा। छात्रा। अहम् शिक्षकः। भवान् कः? अहम् छात्रा। हेतल, भवती का? अहम् छात्रा। छात्रा। एकवारम् अहम्। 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 हस्तस्य उपयोगः। अहम्। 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 भवान्। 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 भवती। भवती। पुनः एकवारम् अहम्। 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 भवान्। भवान्। हा, अत्र भवान्। भवान्। भवती। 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 अहम्। अहम्। भवान्। भवान्। भवती। भवती। अस्तु। अहम् शिक्षकः न। हा, अहम् नायकः। अहम् नायकः। भवान् कः? भवान् मुख्यमंत्री। ना, अहम् नायकः। भवान् कः? हा, भवान् कः? अहम् गायकः। गायकः। ओह, अहम् नायकः। भवान् गायकः। खलनायकः। ओ, नैमेषः। अहम् राष्ट्रपति। राष्ट्रपति। ओ, शोभनम्। अहम् देशभक्तः। सः राष्ट्रपतिः। अहम् देशभक्तः। भवती का? अहम्। अहम्। हाँ। शिक्षण मंत्री का? अहम् शिक्षण मंत्री। शिक्षण मंत्री। ओ, शोभनम्। अहम् सेवकः। अहम् सेवकः। कुलदीप, भवान् कः? अहम् रक्षकः। रक्षकः। उत्तमम्। शोभनम्। किम् अस्ति? दण्डः अस्ति। किम् अस्ति? दण्डः अस्ति। हा, दण्डः अस्ति। मौनम्, अन्यथा न, शिक्षा नास्ति। दण्डः किम्? दण्डः। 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 घटी। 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 किम् अस्ति? घटी। घटी। चषकः। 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 किम्? चषकः। कूपी। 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 धनकोशः। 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 दन्तकूर्चः। दन्तकूर्चः। चमसः। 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 पर्णम्। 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 पुष्पम्। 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 करवस्त्रम्। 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 उपवस्त्रम्। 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 किं वस्त्रम्? उपवस्त्रम्। उपवस्त्रम्। कागदम्। कागदम्। दूरवाणी। दूरवाणी। कंकतम्। कंकतम्। कुञ्चिका। कुञ्चिका। कर्तरी। कर्तरी। मंदिरम्। मंदिरम्। विमानम्। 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 विमानम्।
लोकयानम लोकयानम कारयानम कारयानम धेनुः धेनुः श्वानः श्वानः गृहं गृहं कुटीरं कुटीरं महिला महिला हस्तः हस्तः उत्पीठिका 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 किम लोकयानम हाँ मयूरी लोकयानम शोभनम नौका नौका शुकः शुकः दीपः दीपः ज्योतिः ज्योतिः कंठहारः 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 कर्णाभरणम् कर्णाभरणम् अरे पायल आगच्छतु बालिका अस्ति का अस्ति बालिका अस्ति हाँ बालिका किं करोति हसति ओ अरे उपनेत्रम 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 किम अस्ति उपनेत्रम हाँ उपनेत्रम अस्ति किम अस्ति उपनेत्रम अस्ति धन्यवाद किम अस्ति हाँ यह जानाति हस्तः कुलदीप दंतकुर्चः अस्ति किम अस्ति हाँ अक्षा चमसः चमसः अस्ति एकवारम अस्ति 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 हाँ किम अस्ति लेखनी अस्ति किम अस्ति लेखनी अस्ति विलास किम अस्ति करवस्त्रम अस्ति किम अस्ति करवस्त्रम अस्ति अस्तु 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 दण्डः अस्ति किम अस्ति दण्डः अस्ति किम अस्ति हस्तः अस्ति हस्तः अस्ति अहम् खादामि अहम् भोजनम् खादामि अहम् किम् खादामि भोजनम् भोजनम् खादामि हस्तः अहम् हस्तेन अहम् खादामि अहम् हस्तेन खादामि अहम् हस्तेन खादामि हस्तेन हस्तः हस्तेन हस्तः हस्तेन हस्तेन हस्तः हस्तेन दण्डः दण्डेन दण्डः दण्डेन हस्तः हस्तेन हस्तः हस्तेन पुनः हस्तः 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 हस्तेन हस्तेन दण्डः दण्डः दण्डेन दण्डेन अहम् हस्तेन खादामि अहम् लिखामि मेहुल अहम् लिखामि अहम् लिखामि हाँ हस्तेन हस्तेन संपूर्ण वाक्यम अहम् अहम् हस्तेन लिखामि शोभनम् हस्तेन लिखामि उत्तमम् ताडयामि अहम् मम मित्रम् अर्जुनम् अर्जुन मम मित्रम् अस्ति अहम् अर्जुनम् ताडयामि किं करोमि ताडयामि हस्तः हाँ संपूर्ण वाक्यम् संपूर्णम जीनल अहम् हस्तेन ताडयामि हाँ न शृणोमि पुनः अहम् हस्तेन ताडयामि हस्तेन ताडयामि शोभनम् लालयामि लालयामि उत्तमम् उन्नति अहम् हस्तेन लालयामि लालयामि पुनः सखी समीपे एवम् अहम् एवम् अभिनय अहम् हस्तेन लालयामि उत्तमम् हस्तेन लालयामि ओ अहम् ददामि अहम् ददामि हस्तः ददामि ओ पश्यतु बालकः किं करोति स्वीकरोति हस्तेन स्वीकरोति हाँ संपूर्णं वाक्यम् अहम् हाँ अहम् हस्तेन ददामि हस्तेन ददामि अस्तु हाँ स्थापयामि बोलो स्थापयामि स्थापयामि
हाँ संपूर्ण वाक्य अहम अहम स्थापयामि हाँ अत्र अत्र मित्र अत्र हस्तेन हाँ संपूर्ण वाक्य अहम अहम हस्तेन हस्तेन स्थापयामि स्थापयामि शोभनम शोभनम अस्तु किम अस्ति आलूकम किम अस्ति आलूकम हाँ अहम क्रीडामि अहम् क्रीडामि हाँ शिक्षकः किं करोति क्रीडति क्रीडति किं करोति क्रीडति हाँ कोपि जानाति क्रीडां जानाति कोपि छात्रः क्रीडां जानाति मेहुल हाँ रमुचे हाँ हाँ अत्र एवम् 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 छात्रः क्रीडति छात्रः किं करोति क्रीडति हाँ छात्रः किं करोति क्रीडति हाँ हस्तः हस्तेन हस्तः हस्तेन आलूक एकक्षणम् हस्तः हस्तेन हस्तः हस्तेन आलूक किम् संपूर्णम् आलूकेन आलूकेन हाँ छात्रः किं करोति छात्रः किं करोति कौशल छात्रः क्रीडति छात्रः क्रीडति परन्तु संपूर्णं वाक्यं हाँ अरविन्द छात्रः आलूकेन क्रीडति आलूकेन क्रीडति अस्तु आलूकेन क्रीडति हस्तः हस्तेन हस्तः हस्तेन दण्डः दण्डेन दण्डः दण्डेन चषकः चषकेन हाँ अहं जलं पिबामि चषकः हस्तः हस्तेन चषकः चषकेन संपूर्णं वाक्यं पूर्णं वाक्यं प्रियंका चषकेन हाँ अहम् अहम् चषकेन चषकेन अस्ति किम् संपूर्णं वाक्यं हाँ विलास अहम् चषकेन पिबति किम् किम् जिनल अहम् चषकेन जलं पिबामि जलं पिबामि संपूर्णं वाक्यं अहम् चषकेन जलं पिबामि सर्वे अहम् चषकेन जलं पिबामि अस्तु चषकेन केवलं जलं एव अथवा दुग्धं रसः भिन्नं भिन्नं चायं बॉर्नविटा हां आम्ररसः आम्ररसः अर्थात हाँ पूर्णं वाक्यं चषकेन किं किं पिबति चषकेन हाँ रिद्धि अहम् चषकेन बॉर्नविटा पिबति बॉर्नविटा पिबामि उत्तमं पिबामि हेतल अहम् चषकेन जलं पिबामि हाँ जलं तु सर्वे अन्यत् किमपि अमृतम् अहम् चषकेन अमृतं पिबामि ओ तत्र मनुष्यः नास्ति देवी अस्ति नमस्कारः हाँ चषकः चषकेन चषकः चषकेन हस्तः हस्तेन वस्त्रं वस्त्रेण वस्त्रेण वस्त्रं वस्त्रेण करवस्त्रं करवस्त्रेण करवस्त्रं करवस्त्रेण अहं करवस्त्रेण नासिका स्वच्छं करोमि करवस्त्रेण केन करवस्त्रेण अहम् करवस्त्रेण स्वच्छं करोमि हा करवस्त्रं करवस्त्रेण हस्तः हस्तेन पुष्पं पुष्पेण पुष्पं पुष्पेण हा पूर्णं वाक्यं पूजां करोमि पूर्णं वाक्यं पूर्णं वाक्यं हा मेहुलः पुष्पं पुष्णोमि ना ना इतोपि चिन्तनं पुष्पं पुष्पेण अहं पूजां करोमि अहं पूजां करोमि तत्र उन्नति
अहम पुष्पेण पूजां करोमि। उत्तमं। पुनः अहम पुष्पेण पूजां करोमि। हाँ सर्वे अहम पुष्पेण पूजां करोमि। शोभनम्। मम मित्रं वदामि कृपया पत्रं ददातु। हाँ सर्वं पत्रं ददातु। धन्यवादः मित्र। जलम आवश्यकम्? न न आवश्यकम्। अरे स्वागतम्। आवश्यकम् जलम्? न। भवान् मम अतिथिः अस्ति। आवश्यकम्। हाँ स्वागतम्। स्वीकरोतु अत्र। हाँ पिबतु। पर्याप्तम्। ओहो शोभनम्। अरे मित्र किंचित अधिकं स्वीकरोतु। अरे ओ मित्र अरे रे क्षम्यताम्। चिंता मास्तु चिंता मास्तु। क्षम्यताम्। चिंता मास्तु। हाँ कृपया गच्छतु। अरे मित्र क्षम्यताम्। चिंता मास्तु भो। हाँ क्षम्यताम्। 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 चिंता मास्तु चिंता मास्तु। चिंता मास्तु चिंता मास्तु। पुनः हस्तः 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 हस्तेन हस्तेन। हाँ संपूर्णं वाक्यं अहं हस्तेन। पूर्णं वाक्यं कः अर्जुनः? अहं हस्तेन हस्तेन लिखामि। हाँ पुनः संपूर्णं अल्पा अहम हस्ते हस्त लिखामि। अहम हस्ते।